नमस्कार। प्रातः स्मरणीय परम पूज्य गुरु जी के चरणों में मैं नमन अर्पित करता हूँ। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का स्वागत करता हूँ। यदि आप मेरे चैनल पे पहली बार आए हैं तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यानों का आप श्रवण कर सकें, सुन सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को अधिक से अधिक आप शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। ग्रंथ का पंक्तिशः अध्ययन करें। धन्यवाद। स्वागतम सर्वेभ्यः। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अद्य साहित्यदर्पण ग्रन्थस्य आरम्भं कुर्मः। जानन्ति भवन्तः साहित्यशास्त्रे बहवः ग्रन्थाः सन्ति। तत्र सामान्यतः साहित्यशास्त्रस्य परिचयार्थं साहित्यदर्पणग्रन्थः आधिक्येन पठ्यते। अलङ्कारशास्त्रस्य अपरमपि नाम वर्तते यत् साहित्यशास्त्रम् इति। तत्र अलङ्कारशब्दस्य यद्यपि उपमा अनुप्रासादयः इत्येव अर्थः सर्वैः ज्ञायते, तथापि अलङ्कारः नाम आभूषणम् इत्यर्थः। काव्यस्य आभूषणं यद् भवति स एव काव्यालङ्कारः इत्युच्यते। उपमा अनुप्रासादयः काव्यस्य आभूषणानि, यतोहि काव्यस्य शोभां वर्धयन्ति ते। तेषाम् अलङ्काराणाम् अत्यन्तं विशिष्टं स्थानमस्ति काव्येषु इति हेतोः। यद्यपि रसः काव्यस्य आत्मा स एव मुख्यः, तत्र विमतिरेव नास्ति, तथापि अलङ्काराणामपि प्राधान्यं केचन अङ्गीकुर्वन्ति। अत एव खलु अलङ्कारप्रस्थानमित्यपि एकं प्रस्थानमस्ति। तथापि अलङ्कारशास्त्रम् इत्युक्ते सर्वाण्यपि तत्त्वानि तत्र अन्तर्भवन्ति, न केवलम् उपमा अनुप्रासादयः अलङ्काराः। रसः, वक्रोक्तिः, गुणाः, अलङ्काराः, औचित्यम् इत्यादयः सर्वेपि तत्र अन्तर्भवन्ति। एतादृश काव्यविषयक विचारान् यः ग्रन्थः प्रतिपादयति सः काव्यशास्त्रग्रन्थः इत्युच्यते। पूर्वं यथा उक्तं मया तथा बहवः ग्रन्थाः सन्ति। तत्र साहित्यदर्पणग्रन्थः अन्यतमः। तस्य अध्ययनम् इदानीम् अस्माभिः क्रियते। भवतां पुरतः पुस्तकमस्ति चेत् कृपया पुस्तकं पश्यन्तु। तत्र प्रथमा पंक्तिः एवमस्ति: ग्रन्थारम्भे निर्विघ्नेन प्रारिप्सित परिसमाप्तिकामः वाङ्मयाधिकृततया वाग्देवतायाः सामुख्यमाधत्ते इति अस्ति। तत्र एकैकशः शब्दार्थं, तस्य तात्पर्यं च वैशिष्ट्यं च पश्यामः। ग्रन्थारम्भे, ग्रन्थस्य आरम्भे। ग्रन्थः नाम कः? पञ्चाङ्गकं वाक्यं ग्रन्थः इति ग्रन्थस्य लक्षणमुच्यते।
पञ्चाङ्गकं वाक्यम् इत्युक्ते पञ्च अङ्गानि कानि? विषय विषय पूर्वोत्तरपक्षनिर्णयाः पञ्चाङ्गानि इत्युक्तम्। विषय विषय इत्यनयोः व्यत्यासः भवद्भिः सम्यक् ज्ञेयः। एकत्र विषयः इत्युक्ते षकारः तत्र मूर्धन्यः प्रतिपाद्यः, यः ग्रन्थे प्रतिपाद्यते सः विषयः इति उच्यते। द्वितीयः विषयः इति यदुक्तं तत्र षकारः तालव्यः, विषयः नाम संशयः इत्यर्थः। एवं विषय विषय। तृतीय अंशः भवति पूर्वपक्षः। जानन्ति भवन्तः, यः कोऽपि ग्रन्थकारः भवतु स्वस्य अभिप्रायस्य प्रतिपादनात् प्राक् किं करोति? अन्येषाम् अभिप्रायाणां तत्र प्रस्तुतिं करोति। प्रस्तुतिं कृत्वा तस्य निराकरणमपि कृत्वा युक्तिसहितमेव निराक्रियते। तादृशनिराकरणं कृत्वा स्वस्य अभिप्रायं स्वस्य सिद्धान्तं प्रतिपादयति। इयं पद्धतिः शास्त्रग्रन्थेषु अनुस्रियते सर्वत्रापि। तेन पूर्वोत्तरपक्षनिर्णयाः इत्यत्र पूर्वः नाम पूर्वपक्षः इत्यर्थः। तदनन्तरम् उत्तरपक्षः। उत्तरपक्षः नाम सिद्धान्तः। यस्मिन् ग्रन्थे इदानीं विषयाः प्रतिपादिताः वर्तन्ते, प्रतिपाद्यमानाः सन्ति, तद्विषये सिद्धान्तः मम अभिप्रायः एवमस्ति इति ग्रन्थकारः स्वसिद्धान्तं प्रतिपादयति। तेन उत्तरपक्षः चतुर्थः अंशः। अन्तिमः निर्णयः। पूर्वपक्षिणः अभिप्रायः यदि अङ्गीक्रियते तर्हि किं भवति? किमर्थं सः अभिप्रायः न अङ्गीकर्तव्यः? किमर्थं मयोक्तः सिद्धान्तः एव समीचीनः? इत्यादि विचारान् युक्तिपूर्वकं प्रस्तूय अन्तिमनिर्णयं ददाति ग्रन्थकारः। तेन विषयः विषयः पूर्वपक्षः उत्तरपक्षः नाम सिद्धान्तः पुनः निर्णयः, एते पञ्च अङ्गानि। एतानि पञ्च अङ्गानि यत्र वर्तन्ते सः ग्रन्थः इति कथ्यते। तर्हि ग्रन्थारम्भे, ग्रन्थस्य आरम्भे, इदानीं ग्रन्थारम्भे इति शब्दस्य अर्थं जानीमः। ग्रन्थः नाम पञ्चाङ्गकं वाक्यम् इति ज्ञातं भवद्भिः। तत्र पञ्च अङ्गेषु विषयः प्रथमतया उक्तः। तर्हि विषयः यत्र आरभ्यते तत्रैव खलु ग्रन्थस्य आरम्भः भवति। तर्हि मङ्गलाचरणम् इति यदस्ति सः ग्रन्थे कथम् अन्तर्भवति? यतोहि ग्रन्थस्य पञ्च अङ्गेषु मङ्गलाचरणम् इति नोक्तम्। विषयः इत्येव प्रथमतया उक्तं, तस्य आरम्भः यत्र भवति तत्रैव ग्रन्थारम्भः भवति। अतः अस्माभिः किं करणीयं? ग्रन्थारम्भे इत्यत्र आरम्भपदे लक्षणा स्वीकरणीया। लक्षणा इत्युक्ते यत्र मुख्यार्थः बाध्यते तत्र तत् समीकर्तुम् आरोपिता काचित् क्रिया भवति, लक्षणा व्यापारः इति। तदा लब्धः अर्थः लक्ष्यार्थः इति उच्यते। तेन आरम्भ इत्यस्य अर्थः अत्र बाधितः भवति। आरम्भः इत्युक्ते तत्तु आद्यकृतिः आरम्भः इति उच्यते। आद्यकृतिः इत्युक्ते विषयः एव भवति। अतः मङ्गलाचरणे तत् न समन्वेति। अत एव आद्यकृतिरूप मङ्गलाचरणम् इति यदस्ति, आद्यकृतिः इति यदस्ति आरम्भपदस्य प्रथमवर्णविन्यासावसरे अस्माभिः किं करणीयं? लक्षणया अव्यवहितपूर्ववृत्तित्वं स्वीकरणीयम्। इदानीं मङ्गलाचरणं क्रियते, झटित्येव ग्रन्थः आरभ्यते। एतत् पूर्वक्षणवृत्ति तद्भवति इति लक्षणया ज्ञायते। एवं ग्रन्थारम्भे इत्यस्य अर्थः अस्माभिः ज्ञातः।
द्वितीयशब्दः वर्तते निर्विघ्नेन इति। विघ्नं विना, यतोहि अस्माभिः लोकेऽपि ज्ञायते, वयं यत्किमपि कार्यं आरम्भं कुर्मश्चेत् कदाचित् विघ्नाः आगच्छन्ति, कार्यं तु मध्ये एव विच्छिन्नं भवति, एवमित्यादि मा भूत्। तेन निर्विघ्नपूर्वक परिसमाप्त्यर्थम्। तर्हि विघ्नः नाम कः? विघ्नो नाम समाप्ति प्रतिबंधक दुरित विशेषः। समाप्तिः येन प्रतिबध्यते सः विघ्नः। एवं विघ्नाः यथा मा भवन्तु ते कुत्र गच्छन्ति ते इत्युक्ते निवार्यन्ते। केन निवार्यन्ते? मङ्गलाचरणेन निवार्यन्ते। निर्विघ्नपूर्वक परिसमाप्त्यर्थं मङ्गलाचरणं करणीयम् इति भारतीयः कश्चन सम्प्रदायः। विघ्नेन प्रारिप्सित परिसमाप्ति कामः इति तृतीयं पदमस्ति। प्रारिप्सितं नाम प्रारब्धुम् इष्टम्। तस्य ग्रन्थस्य परिसमाप्तिं कामयते नाम इच्छति कः? ग्रन्थकारः। तेन प्रारिप्सित परिसमाप्ति कामः ग्रन्थकारः किं करोति? वाङ्मयाधिकृततया वाग्देवतायाः साम्मुख्यमादत्ते। प्रायः भवन्तः जानन्ति, देवः एक एव, एको देवः सर्वभूतेषु गूढः इत्यादि उक्तमस्ति खलु वेदेषु। तथापि देवतासु काश्चन देवताः केषुचित् कार्येषु विशिष्टतया पूज्यन्ते। एतद् भवन्तः अपि जानन्ति। यदि सम्पत्तिः इष्यते तर्हि लक्ष्मीः पूज्यते सामान्यतः। विघ्ननिवारणं यदि इष्यते तर्हि गणेशः पूज्यते। एवमित्यादि रीत्या एवमेव सर्वासु देवतासु भवति। अत्र ग्रन्थकारः वाग्देवतां स्तौति। स्तुतौ अपि औचित्यम् अनुस्रियते। एतदपि जानन्ति भवन्तः यत् कदाचित् अस्माभिः अस्माकम् इष्टदेवतां विना अन्या देवता यदि प्रार्थ्यते तत्र सामान्यतः मनोयोगः न भवति। इष्टदेवतया सह यथा मनोयोगः भवति तथा सामान्यतया इष्टेतर देवता याः इष्टदेवताः इति अस्माकं मनः न अङ्गीकरोति। तादृशदेवतानां स्तुतौ किञ्चित् मनोयोगः न्यून एव भवति। किन्तु अत्र ग्रन्थकारस्य इष्टदेवता भवति वाग्देवता। किमर्थमिति चेत् तत्र कारणमपि तेन उक्तमस्ति। वाङ्मयाधिकृततया, वाङ्मयम् अत्र साहित्यशास्त्रं, साहित्यविषयः, तस्य अधिदेवता भवति वाङ्मयाधिदेवता वागधिष्ठात्री। अग्रे वक्ष्यति गिरां देवी इति मंगलपद्ये। एवं वाङ्मयाधिकृततया वाग्देवतायाः साम्मुख्यमादत्ते। साम्मुख्यं नाम आभिमुख्यं, वैमुख्यं नास्ति इत्यर्थः। अनुग्रहः अस्ति इति, अनुग्रहं कामयते इति साक्षात् वाक्यस्य अर्थः भवति। एवं ग्रन्थारम्भे निर्विघ्नेन प्रारिप्सित परिसमाप्तिकामः वाङ्मयाधिकृततया वाग्देवतायाः साम्मुख्यमादत्ते इति प्रथमवाक्यं भवति साहित्यदर्पण ग्रन्थस्य। एवमुक्त्वा अग्रे मङ्गलपद्यं वदति। मङ्गलाचरणं करणीयम् इति तु ज्ञातं भवद्भिः। समाप्तिकामो मङ्गलमाचरेत् इति वेदवाक्यमेव वर्तते। एतदपि जानन्ति भवन्तः।
तर्हि मङ्गलं नाम किम्? अनिष्टनिवर्तकः, इष्टप्रापकः, कर्तव्यकर्मविशेषः मङ्गलं नाम। अनिष्टनिवर्तकः, मङ्गलाचरणेन किं निवार्यते? अनिष्ट नाम अत्र विघ्नः। इष्टप्रापकः, अस्माकम् इष्टं किं तत् प्राप्यते मङ्गलाचरणेन। अत्र ग्रन्थकारस्य इष्टं किं? प्रारब्धः ग्रन्थः निर्विघ्नतया परिसमाप्तिम् एति इति सः इच्छति। एवम् अनिष्टनिवर्तकः, इष्टप्रापकः, कर्तव्यकर्मविशेषः। कर्तव्यकर्म तत्र करणीयमेव मङ्गलाचरणं। यद्यपि मङ्गलाचरणविषये बहवः विवादाः सन्ति, प्रायः भवन्तः द्रष्टुमपि शक्नुवन्ति यदि इच्छन्ति। मुक्तावल्यां तत्र मङ्गलाचरणम् उद्दिश्य मङ्गलाचरणद्वारा समाप्तिः साध्यते इत्यस्मिन् विषये काश्चन विप्रतिपत्तयः तत्र प्रस्तुताः सन्ति। कुत्रचित् ग्रन्थेषु मङ्गलाचरणं कृतं, तथापि तस्य ग्रन्थस्य समाप्तिः न जाता। कुत्रचित् ग्रन्थेषु मङ्गलाचरणं न कृतं किरणावल्यादौ, तथापि तत्र समाप्तिः अभवत्। तर्हि मङ्गलसमाप्त्योः कार्यकारणभाव एव न सिद्ध्यति खलु इत्यादि विचाराः तत्र प्रस्तुताः सन्ति। यदि इच्छन्ति तर्हि तत् पठितुं शक्नुवन्ति भवन्तः। एवं मङ्गलाचरणं कृतम् अनेन साहित्यदर्पणकारेण। समाप्तिः नाम समाप्तिकामनया एव खलु मङ्गलाचरणं कृतं। चरमवर्णध्वंसः नाम अन्तिमवर्णः यदा अस्माभिः उच्चार्यते तदा समाप्तिः भवति। तदनन्तरं पुनः वर्णाः न उच्चार्यन्ते। इदानीं तर्हि मङ्गलपद्यं पश्यामः। शरदिन्दु चेतसि सा मे गिरां देवी, अपहृत्य तमः सन्ततम् अर्थान् अखिलान् प्रकाशयतु इति अस्ति। प्रथमतया अस्य श्लोकस्य मङ्गलश्लोकस्य अन्वयं पश्यामः। यतोहि अन्वयः न ज्ञायते चेत् अर्थः अपि न ज्ञायते। सा शरदिन्दु सुन्दररुचिः गिरां देवी मे चेतसि सन्ततं तमः अपहृत्य अखिलान् अर्थान् प्रकाशयतु इति अस्ति। एकैकशः अर्थं पश्यामः। शरदिन्दु सुन्दररुचिः, शरत्कालीन चन्द्रस्य रुचिः इव सुन्दरी रुचिः यस्याः सा। केवलम् इन्दोः इव कान्तिः अथवा रुचिः यस्याः सा इति वक्तुं शक्यते स्म। शरत्कालः किमर्थम् उक्तः ग्रन्थकारेण इति चिन्तनीयं। यतोहि वयं जानीमः यत् ग्रन्थकाराः, विशेषतः शास्त्रग्रन्थकाराः, अनवश्यकतया चकारमपि न प्रयुञ्जते। तर्हि शरत्कालीन इन्दुः इति किमर्थम् उक्तम् इत्युक्ते, भवन्तः एतत्तु शरत्काले गगनं निर्मलं भवति। जलेन पूरिताः मेघाः सामान्यतः चन्द्रः न आच्छाद्यते मेघैः। निर्मले गगने चन्द्रः अत्यन्तं शोभायमानः दृश्यते लोकैः। तदा तस्य प्रकाशः, चन्द्रस्य प्रकाशः सर्वत्रापि प्रसरति। तादृशः चन्द्रः यथा लोकस्य आनन्दं जनयति स्वस्य कान्त्या,
तथैव स्वकीय सौन्दर्येण या गिरां देवी वाग्देवी लोकाय आनन्दं ददाति। अतः शरदिन्दु सुन्दर रुचिः। अग्रे उच्यते गिरां देवी। गिरां देवी इति विशेष्यं, शरदिन्दु सुन्दर रुचिः इति विशेषणम्। मे चेतसि, मे मम नाम ग्रन्थकारस्य, साहित्यदर्पण ग्रन्थः येन रचितः विश्वनाथ कविराजेन, तस्य चेतसि मनसि सन्ततं सदापि नैरन्तर्येण, यतोहि अग्रे भवद्भिः ज्ञातुं शक्यते यत् रसास्वादे अर्थानां नैरन्तर्येण प्रस्तुतिः भवति चेदेव सम्यक् रसास्वादः भवति, नो चेत् रसास्वादः सञ्जायते। अत एव सन्ततम् इत्युक्तं तेन। नैरन्तर्येण अर्थानां प्रकाशः, तमः अपहृत्य, तमः नाम अन्धकारः। पूर्वं यदुक्तं शरदिन्दु सुन्दर रुचिः इति, तेन उपमानभूत शरदिन्दोः अपि प्रकाशः लोकस्य अन्धकारं निवारयति, तमः निवारयति। तथैव मम हृदि वर्तमानम् अन्धकारम्, अन्धकारं नाम अत्र अज्ञानरूपं तमः अपहृत्य अखिलान् अर्थान् प्रकाशयतु इति अस्ति। अत्र अखिलान् अर्थान् इत्यस्य औचित्यं किञ्चित् पश्यामः। इदानीं जानन्ति भवन्तः, एकः शब्दः उच्चार्यते चेत् तस्य एकः अर्थः अस्माभिः गृह्यते। अस्मात् पदाद् अयमर्थो बोद्धव्यः इति ईश्वरसङ्केतः इति यः अस्ति, तदाधारेण शब्दस्य अर्थः अस्माभिः गृह्यते, सङ्केतितार्थः सामान्यतया गृह्यते। किन्तु काव्ये केवलं सङ्केतितार्थः एव न भवति। यत्र सङ्केतितार्थः बाध्यते तत्र लक्ष्यार्थः इति पूर्वं यथा आरम्भशब्दस्य विवरणावसरे मया उक्तं, तथा यदि मुख्यार्थः बाध्यते तदा तत्र लक्षणावृत्तिः, लक्षणाव्यापारः आरोप्यते शब्दे, पुनः मुख्यार्थपादं समीकृत्य लक्ष्यार्थः अस्माभिः स्वीक्रियते, वाक्यस्य समन्वयश्च क्रियते। तर्हि लक्ष्यार्थः नाम कश्चन अर्थः अस्ति इति ज्ञातं भवद्भिः। इदानीं के अर्थाः? वाच्यार्थः, लक्ष्यार्थश्च। एतदग्रे व्यङ्ग्यार्थः इत्यपि कश्चन अस्ति। एतेषां स्वरूपं तु वयम् अग्रे पश्यामः। इदानीं वाच्यार्थ, लक्ष्यार्थ, व्यङ्ग्यार्थाः, मीमांसकाः इति ये भवन्ति ते तात्पर्यार्थः इत्यपि अर्थस्य अपरं प्रकारं ते अङ्गीकुर्वन्ति। एवम् अर्थाः सन्ति, तान् सर्वानपि अर्थान् प्रकाशयतु, मम बुद्धौ प्रकाशयतु। यद्यपि व्यङ्ग्यार्थः साहित्यशास्त्रस्य वैशिष्ट्यं भवति, वाच्यार्थः सर्वत्र वर्तते, लोकव्यवहारेपि अस्ति, शास्त्रेषु अपि अस्ति। यत्र यत्र मुख्यार्थः बाध्यते तत्र लक्ष्यार्थः अपि भवत्येव, किन्तु व्यङ्ग्यार्थः सर्वत्र न भवति। प्रायः काव्यशास्त्रम् अतिरिच्य वैयाकरणाः व्यङ्ग्यार्थम् अङ्गीकुर्वन्ति, परन्तु तेषां व्यङ्ग्यार्थः तस्य लक्षणादिकम् अन्यदेव। परन्तु साहित्यशास्त्रे वैशिष्ट्यम् अस्ति व्यङ्ग्यार्थस्य इति हेतोः सर्वत्र व्यङ्ग्यार्थः एव भवति इत्यपि न सर्वत्र ध्वनिरागिणा भवितव्यम् इति आनन्दवर्धनेन उक्तमस्ति। व्यङ्ग्यार्थः एव सर्वत्र अस्माभिः इष्यते, तत् सर्वत्र भवेदिति वक्तुं न शक्यते। कुत्रचित् वाच्यार्थः एव विवक्षितः भवति, कविविवक्षितः, स एव सुन्दरः अपि भवति, चमत्कारकः अपि भवति। कुत्रचित् लक्ष्यार्थः तथा भवति।
अतः यत्र व्यङ्ग्यार्थः प्रधानः न भवति तत्र वाच्यार्थः एव आद्रियते कविभिः अपि सहृदयैरपि। अत एव काव्यविभागकरणावसरे उत्तमकाव्यम् इति यद् अङ्गीक्रियते तदनन्तरं गुणीभूतव्यङ्ग्यः इत्यपि कश्चन काव्यप्रकारः अङ्गीकृतः इति जानन्ति भवन्तः। एवं रीत्या ये अर्थाः सन्ति तान् सर्वानपि अर्थान् मे चेतसि प्रकाशयतु का सा वाग्देवी इति साहित्यदर्पणकारेण वाग्देवता स्तुता। अत्र कः विशेषः वर्तते पश्यामः। सा शरदिन्दुसुन्दररुचिः इति तेन उक्तं साहित्यदर्पणकारेण। सा इति तच्छब्दः प्रयुक्तः। तच्छब्दः यत्र यत्र भवति तत्र यच्छब्दोऽपि भवेत् न वा? यत्तदोः नित्यसम्बन्धः इति अस्ति नियमः, परन्तु अत्र यच्छब्दः नास्ति। तर्हि कथम् अन्वयः क्रियते? यत्र तच्छब्दः प्रसिद्धार्थकः भवति, अनुभूतार्थकः भवति अथवा प्रक्रान्तार्थकः भवति तत्र तच्छब्दस्य यच्छब्दः नापेक्षते। अत्रापि शरदिन्दुसुन्दररुचिः गिरां देवी अत्यन्तं प्रसिद्धा। प्रसिद्धार्थत्वात् अत्र तच्छब्देन सह यच्छब्दः न प्रयुक्तः। एवं सम्पूर्णतया अस्य पद्यस्य अर्थः कः भवति? प्रसिद्धा शरच्चन्द्रनिर्मलकान्तिः वाग्देवी विश्वनाथकविराजस्य मनसि विद्यमानम् अज्ञानं नाम तमः विनाश्य सकलान् वाच्यलक्ष्यव्यङ्ग्यान् अर्थान् प्रकाशयतु इति अस्य श्लोकस्य अर्थः भवति। अस्मिन् पद्ये कः अलङ्कारः वर्तते? जानन्ति भवन्तः, इदानीं ग्रन्थस्य विषयः यः वर्तते सः विषयः सामान्यतया आरम्भे इत्युक्ते मङ्गलपद्ये एव सामान्यतया ग्रन्थकारैः सूच्यते, न तु स्पष्टतया उच्यते, शब्दैः उच्यते, परन्तु सूच्यते। अत्रापि तथैव अस्मिन् पद्ये उपमालङ्कारः अस्ति। गिरां देवी उपमेयं भवति, शरदिन्दुः इति उपमानं भवति। साधारणधर्मः कः? तमसः नाशनम्। उपमानेन सह यदि सम्बध्यते तर्हि तमसः अन्धकारस्य नाशनं। गिरां देव्याः उपमेयेन सह यत् सम्बध्यते तत्र अज्ञानरूपतमसः नाशनं, तमो नाशनं। तेन तमो नाशनं रूप साधारणधर्मः अस्ति। इदानीं गिरां देवी किं निवारयति? अज्ञानरूप अंधकारं निवारयति, तमः निवारयति। यद् मूर्तं वस्तु भवति तस्य नाशनं सुलभम्, अमूर्तस्य नाशनं नाम कष्टमेव। तेन शरदिन्दुः यत् जगति वर्तमानम् अंधकारं यद्यपि मूर्तरूपं न तस्य, तथापि यतोहि तमः नाम तेजोभावः इत्येव अङ्गीकृतो वर्तते, तथापि अत्र अस्मिन् प्रस्तुतसन्दर्भे वयम् एवं चिन्तयामः, सर्वत्र तमः प्रसृतः वर्तते, शरदिन्दुः तत् तमः निवारयति। किन्तु वाग्देवतायाः सामर्थ्यम् इतोपि अधिकं। मनसि वर्तमानम् अज्ञानरूपं तमः सा निवारयति। अतः शरदिन्दोः अपेक्षया गिरां देव्याः एव आधिक्यमुक्तम्। आधिक्यमुक्तमिति हेतोः किं सञ्जातम्? इदानीम् उपमानापेक्षया उपमेयस्य आधिक्यं सञ्जातम्। उपमालङ्कारे न्यूनगुणम् उपमेयम् अधिकगुणम् उपमानम् इति उक्तमस्ति।
उपमानापेक्षया न्यूनगुणमेव भवति उपमेयं। तेन अधिकगुणेन उपमानेन सह तस्य उपमां कृत्वा सादृश्यं संसाध्य कविः उपमेयस्य उत्कृष्टतां वक्तुमिच्छति। अत एव मुखम् उपमेयं ततोपि अधिकगुणेन चन्द्रेण सह उपमीयते। किन्तु यदि एतद् विपरीतं भवति, नाम उपमेयमेव अधिकं भवति, उपमानं ततोपि न्यूनं भवति, तथा भवति चेत् तत्र उपमालङ्कारः न भवति, किन्तु व्यतिरेकालङ्कारः भवति। अत्रापि स एव अलङ्कारः वर्तते, किन्तु वाच्यः न व्यङ्ग्यः। कुतः इति चेत् तत्र व्यक्ततया गिरां देवी एव अधिका इति तु नोक्तं, केवलं सूचितम्। अतः उपमानभूतात् शरदिन्दोः उपमेयभूता गिरां देवी एव श्रेष्ठतरा। एवं व्यतिरेकालङ्कारस्य ध्वनिः अत्र वर्तते। एवं अलङ्कारध्वनिः इति कश्चन अत्र उक्तः। ध्वनौ अपि वस्तुध्वनिः, अलङ्कारध्वनिः, रसादिध्वनिः इति अस्ति प्रकारत्रयम्। यत्र केवलं यः रसः अपि न अलङ्कारोऽपि न तद् वस्तु भवति, तस्य व्यङ्ग्यः अपि ध्वनिः इति उच्यते। नाम प्राधान्येन यदि वस्तु व्यज्यते। पुनः अलङ्कारः एव यत्र ध्वन्यते सः अलङ्कारध्वनिः इत्युच्यते। अग्रे तु रसध्वनिः इति। अत्र श्लोके, मङ्गलश्लोके रसध्वनिः अपि अस्ति। तत् कथमिति पश्यामः। काव्यस्यात्मा रसः। तस्य स्वरूपनिरूपणावसरे आलङ्कारिकैः स्पष्टतया उच्यते यत् रसः सर्वदापि व्यङ्ग्यः एव, वाच्यः कदापि न भवति इति। तेन रसः इति शब्देन केवलं नवरसाः एव गृह्यन्ते वा अथवा अन्यदपि गृह्यते वा इत्युक्ते भावाः अपि गृह्यन्ते। रसादिः इत्यत्र रसः, भावः, रसाभासः, भावाभासः, भावोदयः, भावशान्तिः, पुनः भावशबलता, भावसन्धि इत्यादयः गृह्यन्ते। एते अष्टौ गृह्यन्ते। तेन यत्र शृङ्गारादयः नवरसाः व्यज्यन्ते तत्र रसध्वनिः इति उच्यते। यत्र रत्यादयः स्थायीभावाः, पुनः हर्ष चिन्तादयः व्यभिचारिभावाः व्यज्यन्ते तत्र भावध्वनिः इति उच्यते। तत्रापि विशिष्टतया स्थायीभावेषु शृङ्गाररसस्य स्थायीभावः परिगण्यते। सः रतिभावः द्विधा विभक्तः। द्विधा विभक्तः इत्युक्ते यदि स्त्रीपुरुषयोः विषयः तत्र वर्ण्यते तर्हि तत्र शृङ्गाररसः भवति, रतिः तस्य स्थायीभावः भवति। किन्तु यदि देवादिविषयः उच्यते, तत्र कस्यचित् भक्तिः इत्यादि यदि उच्यते सापि रतिरेव, किन्तु देवादिविषया रतिः भावः इति उच्यते। तेन अस्माभिः भक्तिः इति उच्यते खलु, भक्तिरसः इत्ययं विषयोऽपि बहुधा चर्चितः विद्वद्भिः। भक्तिः रसः वा भावः वा इत्यत्रापि विवादाः वर्तन्ते। तथापि आलङ्कारिकैः भक्तिः भावरूपेणैव अङ्गीकृता। तथैव वात्सल्यरसः अपि, वात्सल्यमपि रसः इति नाङ्गीक्रियते, सोऽपि भावः एव। तेन देव राज पुत्रादिविषया रतिः या भवति तत्र सा रतिः भावत्वेन परिगण्यते। अत्र तर्हि कः व्यङ्ग्यः भवति इति पश्यामः। रसध्वनिर्वा भावध्वनिर्वा। अत्र रतिः वर्तते। कीदृशी रतिः वर्तते? कविगत वाग्देवता विषयक रतिः।
कवेर्मनसि वाग्देवता विषये भक्तिरस्ति, तेन कविगत वाग्देवता विषयकरतिः अत्र व्यज्यते। तेन वाग्देवता विषयः नाम देवविषयः अभूत्। अतः देवविषयारतिः किमिति उच्यते? भावः इति उच्यते। अतः अत्र तादृशरतेः व्यङ्ग्यः अस्ति, ध्वनिरस्ति इति हेतोः अत्र भावध्वनिः अपि अङ्गीक्रियते। एवम् अस्माभिः अद्य साहित्यदर्पणस्य आरम्भिकः भागः दृष्टः। अत्र के विषयाः अस्माभिः दृष्टाः इति किञ्चित् समासेन पश्यामः। आदौ ग्रन्थारम्भे इत्युक्तं, तत्र ग्रन्थः कः इति अस्माभिः दृष्टं। पुनः आरम्भपदस्य समन्वयः दृष्टमस्ति। इति शब्देन किमुच्यते, विघ्नो नाम कः इत्यपि ज्ञातं। पुनः प्रारिप्सितपरिसमाप्तिकामः इत्यस्य अर्थः अपि ज्ञातः, सः कः इत्यपि ज्ञातं। वाग्देवतायाः सामुख्यम् इच्छति सः इत्यपि ज्ञातं। तत्र औचित्यमपि तेन उक्तं वाङ्मयाधिकृततया इति। एवं रीत्या एते विषयाः अस्माभिः ज्ञाताः। पुनः मङ्गलपद्ये विशेष्य विशेषणभावः कथमित्यपि ज्ञातं। का देवी स्तुता, सा कथम् उपमानापेक्षयापि आधिक्यं भजते। अस्मिन् पद्ये अलङ्कारध्वनिः कथं भवति, वाच्यः अलङ्कारः कः वर्तते, पुनः रसध्वनिर्वा भावध्वनिर्वा, एवमित्यादि विषयाः अस्माभिः सम्यक् ज्ञाताः सन्ति। पुनः वयं श्वः एनम् एव विषयम् अनुवर्तयामः। अस्माकम् अग्रिमविषयः भवति काव्यस्य प्रयोजनं। तं विषयं वयं श्वः पश्यामः।